ओम मुनित्रयं नमस्कृत्य तुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्ताधिकशततमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ तावत् खर्व गर्व इति एतद्धातुद्वयं दर्पार्थे पठितं। तदनन्तरम् अर्वशर्वशर्वहिंसायाम् एते धातवः पठिताः। ततः इदितः केचन धातवः पठिताः, यथा इवि व्याप्तौ पिवि मिमिणिवि सेचने हिवि दिवि धिवि जिवि प्रीणनार्थाः। तत्र धिव इति धातोः विषये, धिवि इति विषये, क्रिवि इत्यस्य च विषये केचन विशेषाः पठिताः। तत्र आदौ धिन्विकृण्व्यो रच इति सूत्रं पठितं। तेन उक्तं धिन्विकृण्व्योः धातोः अकारान्तादेशः स्यात् उप्रत्ययश्च शप् विषये। अतः तत्र धिनोति धिनुतः धिन्वन्ति इत्यादीनि रूपाणि साधितानि। तदनन्तरं वसि मसि विकल्पेन तत्र उ इत्यस्य लोपः अग्रिमसूत्रद्वारा पठितः। तच्च सूत्रं लोपश्च आस्यान्यत्र स्यां मोहो इति। तत्र उक्तम् असंयोगपूर्वः यः प्रत्यय उकारः तदन्तस्य अङ्गस्य लोपः स्यात् मोहपरयोः इति। अतः धिन्वः धिन्वः धिन्मः धिनुमः इत्यादीनि रूपाणि च तत्र अस्माभिः साधितानि। मिपि परतः तु परत्वात् गुणः भवति इति उक्तम्। अतः धिनोमि इति अपि रूपं भवति, इति रूपं भवति एकवचने। द्विवचने बहुवचने तु विकल्पः। तदनन्तरं लोटि कश्चन विशेषः, तदर्थम् उतश्च प्रत्ययादसंयोगपूर्वात् इति सूत्रं पठितम्। असंयोगपूर्वः यः प्रत्यय उकारः तदन्तात् अङ्गात् परस्य हेर्लुकु स्यात् इति तस्य अर्थः अस्माभिः दृष्टः। धिनु, धिनवानि धिनवाव धिनवाम इत्यादीनि रूपाणि साधितानि। तदनन्तरं जिवि धातोः अपि रूपाणि उक्तानि। ततः रिवि रवि धवि एते गत्यर्थाः धातवः पठिताः। तदनन्तरं कृवि इति धातोः कृणोति इत्यादीनि रूपाणि तत्र सर्वाणि अपि धिवि धातुवदेव अस्माभिः पठितानि इति। एतावन्तः धातवः गते पाठे पठिताः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र उक्तं यत् नित्यत्वात् उकारलोपात् पूर्वमाडिति निभावस्याप्युपलक्षणम्। उकारलोपे कृते अकृते च निभावस्य आडागमस्य च प्रवृत्त्या नित्यत्वात् उकारलोपात् पूर्वमेव निभावाडागमयोः कृतयोः उकारलोपस्याप्रसक्तौ आटः पित्वेन ङित्वाभावात् उकारस्य गुणे अवादेशे च धिनवानीति रूपमिति भावः। अधिनोत् धिनुयात् धिन्व्यात् अधिन्वीत् अधिन्विष्यत् इत्यादीनि इति व्याख्यायां पठितं। तदनन्तरं व्याख्यायां पङ्क्तिः आसीत् कृणोत्इत्यादि धिविवद्रूपाणि इति भावः। अयं स्वादौ च इति कः क्रिविरित्यर्थः। क्रिविधातुः स्वादिगणे अपि पठ्यते इति
व्याख्यायाम् एतावांश्च भागः स्पृष्टः, एतावत् पर्यन्तः भागः दृष्टः। ततः एतावान् विशेषः गते पाठे प्रवृत्तः। 7,000तमः पाठः गतपाठः एषः आसीत्। अधुना तावत् भुवादिप्रकरणस्य अस्य 8,100तमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अग्रे व्याख्याता इङ्गितं करोति अवरक्षणेति, परन्तु अव इति अग्रे अस्ति। अस्माभिः मूले ततः अपि पूर्वम् अग्रिमः धातुः पठनीयः वर्तते। गतपाठे क्रिवि इति 98,500तमः धातुः पठितः। 99,500तमः धातुः भवति अधुना अग्रे मवा इति। तस्य रूपाणि अत्र वक्तव्यानि वर्तन्ते। मव बन्धने, बन्धनार्थकः अयं धातुः भवति। सम्यक्। तर्हि तत्र लटि मवति मवतः मवन्ति मवसि मवथः मवथ मवामि मवावः मवामः एवं रूपाणि। लिटि णलि णलि द्वित्वादिकं कृत्वा उपधः वृद्धिः अपि च णरुत्तमो वा इत्यादिकं स्मर्तव्यम्। एत्वाभ्यासलोपो अपि अत्र चिन्तनीयम्। अतः ममाव मेवतुः मेवुः, मेविथ मेवथुः मेव, ममाव ममव मेविव मेविम। ततः लुट् मविता मवितारो मवितारः मवितासि मवितास्थः मवितास्थ मवितास्मि मवितास्वः मवितास्मः। ततः लृट् मविष्यति मविष्यतः मविष्यन्ति मविष्यसि मविष्यतः मविष्यतः मविष्यामि मविष्यावः मविष्यामः। ततः लोट् मवतु मवतात् मवतां मवन्तु मवमवतात् मवतं मवत मवानि मवाव मवाम। ततः लङ् अमवत् अमवताम् अमवन् अमवः अमवतम् अमवत अमवम् अमवाव अमवाम। ततः लिङ् मवेत् मवेतां मवेयुः मवेह मवेतं मवेत मवेयं मवेव मवेम। आशीर्लिङ् मव्यात् मव्यास्तां मव्यासुः मव्याह मव्यास्तं मव्यास्थं मव्यासं मव्यास्व मव्यास्म। तदनन्तरं लुङ् लकारे अतो हलादेर्लघोः इति स्मर्तव्यम्। अमावीत् अमवीत् अमाविष्टाम् अमविष्टाम् अमाविषुः अमविषुः अमावीः अमवीः अमाविष्टम् अमविष्टम् अमाविष्ट अमविष्ट अमाविषम् अमविषम् अमाविश्व अमविश्व अमाविष्म अमविष्म। ततः लृङ् अमविष्यत् अमविष्यताम् अमविष्यन् अमविष्यः अमविष्यतम् अमविष्यत अमविष्यम् अमविष्याव अमविष्याम इति अस्य धातोः रूपाणि भवन्ति। अधुना अग्रे मूले तत्र मवति मेवतुः मेवुः अमवीत् अमावीत् इत्यादीनि रूपाणि प्रदत्तानि, तानि सर्वाणि अपि अस्माभिः उक्तान्येव। अग्रे धातुः वर्तते 600तमः धातुः आवा इति। तस्य अनेकः अर्थः अस्ति। पश्यन्तु, रक्षणगतिकान्तिप्रीतित्र्यवगमप्रवेशश्रवणस्वाम्यर्थयाचनक्रियेच्छा आदानभाववृद्धिषु एतावन्तः अर्थाः वर्तन्ते। स्वाम्यर्थः ऐश्वर्यम् इति कथयति खलु। पश्यन्तु, रक्षणार्थे वर्तते, क्रमशः पश्यन्तु, रक्षणार्थे वर्तन्ते, गत्यर्थे वर्तन्ते, कान्त्यर्थे, प्रीत्यर्थे, तृप्त्यर्थे, अवगमार्थे, प्रवेशार्थे, श्रवणार्थे, स्वाम्यर्थे। स्वाम्यर्थ नाम ऐश्वर्यं, तद्व्याख्याता कथयति ऐश्वर्यं। याचनार्थे, याचनक्रिया, प्रायः याचनक्रिया इति एकमेव विवक्षितं स्यात् इति चिन्तयामि। एवं खलु। नैव, क्रिया इति भिन्नं, नाम करणम् इति भावः। अस्तु, भिन्नं स्वीकुर्मः। इच्छार्थे, सम्यक्, दीप्त्यर्थे, अवाप्त्यर्थे, अवाप्ति नाम प्राप्ति, आलिङ्गनार्थे, हिंसार्थे, आदानार्थे, भावार्थे,
वृद्ध्यर्थे खलु। एवं रीत्या उपविंशाः अर्थाः धातोः अस्य वर्तन्ते। सम्यक्। तर्हि रूपाणि वदामः। तत्र लटि तावत् अवति अवतः अवन्ति एवं खलु। अवसि अवथः अवथ अवामि अवावः अवामः। लटि तत्र अत आदेः इति स्मर्तव्यम्। अतः सवर्णदीर्घः भवति। आव आवतुः आवुः। तत्र मूले अपि एकं रूपं दत्तमस्ति लिटः अपि। आदौ लटः दत्तम् अवति, तदनन्तरं लिटः आव। अतः आव आवतुः आवुः, आविथ आवथुः आव, आव आविव आविम। लुटि अविता अवितारो अवितारः अवितासि अवितास्थः अवितास्थ अवितास्मि अवितास्वः अवितास्मः। ततः लृट् अविष्यति अविष्यतः अविष्यन्ति अविष्यसि अविष्यथः अविष्यथः अविष्यामि अविष्यावः अविष्यामः। तदनन्तरं लोट् लोटि अवतु अवतात् अवताम् अवन्तु अव अवतात् अवतम् अवत अवानि अवाव अवाम। ततः लङ् आडागमः आटश्च इति कार्यद्वयं स्मर्तव्यम्। आवत् आवताम् आवन् आवः आवतम् आवत आवम् आवाव आवाम। ततः लिङ् अवेत अवेताम् अवेयुः अवेः अवेतम् अवेत अवेयम् अवेव अवेम। ततः आशिलिङ् अव्यात् अव्यास्ताम् अव्यासुः अव्याः अव्यास्तम् अव्यास्त अव्यासम् अव्यास्व अव्यास्म। ततः लुङ् आवीत् आविष्टाम् आविषुः एवं खलु। आड्जादीनाम् इति अपि च आटश्च। आवीः आविष्टम् आविष्ट आविषम् आविश्व आविष्म। ततः लृङ् अत्रापि आडागमः। आविष्यत् आविष्यताम् आविष्यन् आविष्यः आविष्यतम् आविष्यत आविष्यम् आविष्याव आविष्याम। समीचीनम्। व्याख्याता अग्रे कथयति मा भवान् अवीत् इति। मूले उक्तं खलु मा भवान् अवीत्। तत्र कथयति व्याख्याता नेटि इति न वृद्धिः एवं खलु। इडादौ सिचि परतः वृद्धिः न भवति इति खलु उच्यते। अतः तत्र तेन वृद्धिः निषिध्यते। अतः आवीत् इत्येव भवति इति भावः। सम्यक् इति अस्ति विशेषः। तदनन्तरम् अग्रे कथयति मव्यादयः अवत्यन्ताः परस्मैपदिनः गताः। एवम् अत्र परस्मैपदिनः अपि सम्पन्नाः। अग्रे कथयति मूले धावु गतिशुद्ध्योः स्वरितेत्। व्याख्याता कथयति गति इति धावु गति इति उदिदयं नाम अयं धातुः उदित् वर्तते। स्वरितेदिति कथयति ततश्च कर्तृगामिनि फले आत्मनेपदम् अन्यथा परस्मैपदमिति भावः एवं खलु। स्वरितेतः धातवः उभयपदिनः भवन्ति एवं खलु। अतः आत्मनेपदी परस्मैपदपक्षे अपि रूपाणि भविष्यन्ति, आत्मनेपदपक्षे अपि रूपाणि भविष्यन्ति। सम्यक्। परस्मैपदपक्षे रूपं प्रदत्तं वर्तते मूले धावति इति। लिटः अपि एकं रूपं प्रदत्तं वर्तते दधावः। यद्यपि मूले धावति धावते दधाव दधावे एवं रूपाणि दत्तानि वर्तन्ते। वयम् आदौ परस्मैपदरूपाणि वदामः क्रमशः, तदनन्तरम् आत्मनेपदरूपाणि वदिष्यामः। धावति धावतः धावन्ति धावसि धावथः धावथ धावामि धावावः धावामः। गत्यर्थे शुद्ध्यर्थे च वर्तते। शुद्धिः नाम प्रक्षालनपरा शुद्धिः अथवा कीदृशी अपि शुद्धिः स्वीकर्तुं शक्यते। दन्तधावनम् इत्यादिषु उच्यते खलु, तत्र अयमेव धातुः। ततः अग्रे लिट् भवति। दधाव दधावतुः दधावुः
द लिट् अत्र दधाव इति अस्ति खलु, सेडेव अयं धातुः खलु, अतः मध्यमपुरुषस्य एकवचने धाव धाव सि सि स्थाने थल् भवति खलु, धाव धाव थ, दधाविथ इति भविष्यति। दधाविथ दधावथुः दधाव, दधाव दधाविव दधाविम इति लिटि। ततः लुट् धाविता धावितारो धावितारः धावितासि धावितास्तः धावितास्थ धावितास्मिन् धावितास्वः धावितास्मः। ततः लृट् धाविष्यति धाविष्यतः धाविष्यन्ति धाविष्यसि धाविष्यथः धाविष्यथः धाविष्यामि धाविष्यावः धाविष्यामः। ततः लोट् धावतु धावतात् धावतात् धावतु धावतात् धावतं धावत नैव धावतु धावतात् धावतां धावन्तु धावतात् धावतं धावत धावानि धावाव धावाम। ततः लङ् अधावत् अधावताम् अधावन् अधावः अधावतम् अधावत अधावम् अधावाव अधावाम। ततः लिङ् धावेत् धावेतां धावेयुः धावेः धावेतं धावेत धावेयं धावेव धावेम। आशिलिङ् धाव्यात् धाव्यास्तां धाव्यासुः धाव्याः धाव्यास्तं धाव्यास्त धाव्यासं धाव्यास्व धाव्यास्म। ततः लुङ् अधावीत् अधाविष्टाम् अधाविषुः अधावीः अधाविष्टम् अधाविष्ट अधाविषम् अधाविश्व अधाविष्म। लृङ् अधाविष्यत् अधाविष्यताम् अधाविष्यन् अधाविष्यः अधाविष्यतम् अधाविष्यत अधाविष्यम् अधाविष्याव अधाविष्याम। तदनन्तरम् आत्मनेपदपक्षे अपि रूपाणि अत्र वक्तव्यानि। धावते धावेते धावन्ते धावसे धावेते धावथे धावे धावे धावावहे धावामहे। लिट् वकारः अन्ते अस्ति इण्णन्तः अयं धातुः एवं खलु, अतः इणशीध्वं लुङ्टां ध्वङ्गात् विभाषेटः इति स्मर्तव्यं। सेट् तु अयं धातुः अस्ति एव, अतः दधावे दधावाते दधाविरे दधाविषे दधावाथे दधाविद्वे दधाविड्वे दधाविषे दधावे दधाविवहे दधाविमहे। ततः लोट् धाविता धावितारो धावितारः धावितासे धावितासाथे धाविताद्वे धाविताहे धावितास्वहे धावितास्महे। ततः लृट् धाविष्यते धाविष्येते धाविष्यन्ते धाविष्यसे धाविष्येथे धाविष्यद्वे धाविष्ये धाविष्यावहे धाविष्यामहे। ततः लोट् धावतां धावेतां धावन्तां धावस्व धावेतां धावध्वं धावै धावावहै धावामहै। ततः लङ् अधावत अधावेताम् अधावन्त अधावथाः अधावेताम् अधावध्वम् अधावे अधावावहि अधावामहि। लिङ् धावेता धावेयातां धावेरन् धावेथाः धावेयातां धावेध्वं धावेया धावेवहि धावेमहि। ततः आशिलिङ् धाविशीष्ट धाविषीयास्तां धाविषीरन् धाविशीष्ठाः धाविषीयास्तां धाविषीध्वं धाविषीय धाविषीवहि धाविषीमहि। ततः लुङ् अधाविष्ट अधाविषाताम् अधाविषत अधाविष्ठाः अधाविषाताम् अधाविड्ध्वम् अधाविध्वम् अधाविषि अधाविष्वहि अधाविष्महि। आशिलिङ्गि अपि मध्यमपुरुषस्य बहुवचने धाविषीध्वं धाविषीध्वम् एवं। तदनन्तरं लृङ् अधाविष्यत अधाविष्येताम् अधाविष्यन्त अधाविष्यथाः अधाविष्येताम् अधाविष्यध्वम् अधाविष्ये अधाविष्यावहि अधाविष्यामहि इति अस्य धातोः रूपाणि भवन्ति। समीचीनम्। इदानीम् अथोष्मान्ताः आत्मनेपदिनः इति कथयति खलु, नाम ऊष्मवर्णान्ताः। ऊष्मवर्णाः के? शशसहाः ऊष्माणः एते वर्तन्ते खलु। एते क्वयावत् भविष्यन्ति इति चेत् अग्रे धातुः वर्तते घुषि कान्तिकरणे, सः धातुः वर्तते 25,600 धातुः वर्तते एवं खलु। प्रकृते च अस्य धातोः संख्या वर्तते
द्व्यधिकषड्शतम् एवं खलु। नाम इतोपि अस्माभिः अग्रे अत्र 50 धातवः पठनीयाः वर्तन्ते एवं खलु। अतः प्रकृते अग्रे गच्छामः। नाम ऊष्मवर्णान्ताः भविष्यन्ति एते सर्वेपि धातवः। व्याख्याता कथयति तत्र धुक्ष इत्यारभ्य, धुक्ष अस्ति खलु मूले, धुक्ष धीक्ष सन्दीपनक्लेशनजीवनेषु इत्यादि कथयति। इत्यारभ्य कासृधातोः प्राक् षकारान्ताः। कासृ इति धातुः दक्ष भाष रासृ कासृ अस्ति खलु, त्रयोविंशत्यधिकशततमः धातुः। ततः पूर्वमेते षकारान्ताः वर्तन्ते एवं खलु। अस्तु, एतावत् पर्यन्तान् आदौ पठामः, तदनन्तरम् अग्रे गच्छामः। अग्रे किं कथयति, अथ तत्र क्लेशधातुरेकः षकारान्तः। षकारान्तः इति पठितवान् खलु एषः। एते नाम अग्रे षकारान्तः सन्ति सर्वे। तत्र क्लेशधातुः एकः षकारान्तः, नाम एषु एव क्लेश इति कश्चन सकारान्तः वर्तते अस्ति। 7,600तमः धातुः नाम एते ये षकारान्ताः वर्तन्ते तेषु एकः षकारान्तः वर्तते, नाम तालव्यान्तः। अन्ये सर्वेपि षकारान्ताः वर्तन्ते इति भावः। समीचीनम्। अग्रे व्याख्याता दीक्षमौण्ड्येति इति कथयति। ततः पूर्वं ये धातवः वर्तन्ते तेषां रूपाणि वयं वदामः। तत्र धुक्ष धिक्ष सन्दीपनक्लेशनजीवनेषु इति कथयति। सन्दीपनं नाम तत् प्रज्वलितं कुर्मः खलु, प्रज्वलनार्थे। क्लेशनः नाम क्लेशः, क्लेशदानं। जीवनेषु नाम कस्यचित् कृते कस्यचित् जीवनं, तादृशे अर्थे एतद्धातुद्वयं भवति इति भावः। तत्र मूले धुक्षते दुदुक्षे धिक्षते दिधिक्षे इति लटः लिटः च एकमेकं रूपं धातुद्वयस्यापि दत्तं वर्तते। वयं क्रमेण सर्वाणि रूपाणि वदामः। तत्र षकारः यः वर्तते सः इणप्रत्याहारेण अन्तर्भवति, अतः विभाषेटः इत्यस्य विषयः अधुना न भवति। इणशीध्वनुण्डान् धोङ्गात् इत्यस्य तु यत्र यत्र प्राप्तिः अस्ति तत्तु समर्थव्यम्। अस्तु, तर्हि लटि धुक्षते धुक्षते धुक्षेते धुक्षन्ते धुक्षसे धुक्षेथे धुक्षध्वे धुक्षे धुक्षावहे धुक्षामहे। लिटः रूपमेकं मूले प्रदत्तं दुधुक्षे इति। अतः प्रकृते दुधुक्षे दुधुक्षाते दुधुक्षिरे दुधुक्षिषे दुधुक्षाथे दुधुक्षिध्वे दुधुक्षे दुधुक्षिवहे दुधुक्षिमहे। समीचीनं। तदनन्तरं लुट् दुक्षिता दुक्षितारौ दुक्षितारः दुक्षितासि दुक्षितास्थः दुक्षितास्था दुक्षितास्मि दुक्षितास्वः दुक्षितास्मः। ततः लृट् दुक्षिष्यते दुक्षिष्येते दुक्षिष्यन्ते दुक्षिष्यसे दुक्षिष्येथे दुक्षिष्यध्वे दुक्षिष्ये दुक्षिष्यावहे दुक्षिष्यामहे। लोट् दुक्षतां दुक्षेतां दुक्षन्तां दुक्षस्व दुक्षेतां दुक्षध्वं दुक्षै दुक्षावहै दुक्षामहै। तदनन्तरं लङ् अधुक्षत अधुक्षेताम् अधुक्षन्त अधुक्षथाः अधुक्षेताम् अधुक्षध्वम् अधुक्षे अधुक्षावहि अधुक्षामहि। ततः लिङ् दुक्षेत दुक्षेयातां दुक्षेरन् दुक्षेथाः दुक्षेयातां दुक्षेध्वम् दुक्षेय दुक्षेवहि दुक्षेमहि। आशीर्लिङ् दुक्षिशिष्ट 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 दुक्षिशियास्तां दुक्षिशीरन् धूक्षिशिष्ठः धूक्षिशीयास्तां धूक्षिशीध्वम् धूक्षिशीय धूक्षिशीवहि धूक्षिशीमहि। एवं खलु। लुङ् अधुक्षिष्ट अधुक्षिषाताम् अधुक्षिषत अधुक्षिष्ठाः अधुक्षिषाथाम् अधुक्षिध्वम् अधुक्षिषि अधुक्षिष्वहि अधुक्षिष्महि। ततः लृङ्
अधुक्षिष्यता अधुक्षिष्येताम् अधुक्षिष्यन्त अधुक्षिष्यथाः अधुक्षिष्येथाम् अधुक्षिष्यध्वम् अधुक्षिष्ये अधुक्षिष्यावहि अधुक्षिष्यामहि। एवम् अत्र रूपाणि। अग्रे धिक्ष अस्ति, तस्य लटः एकं रूपं मूले प्रदत्तं। धिक्षते इति सम्यक्। अतः लटि धिक्षते धिक्षेते धिक्षन्ते, धिक्षसे धिक्षेथे धिक्षध्वे, धिक्षे धिक्षावहे धिक्षामहे। लिटः एकं रूपं दत्तं दिधिक्षे, दिधिक्षे दिधिक्षाते दिधिक्षिरे, दिधिक्षिषे दिधिक्षाथे दिधिक्षिध्वे, दिधिक्षे दिधिक्षिवहे दिधिक्षिमहे। सम्यक्। ततः लुट् धिक्षिता धिक्षितारु धिक्षितारः धिक्षितासि धिक्षितासे धिक्षितासाथे धिक्षिताध्वे धिक्षिताहे धिक्षितास्वहे धिक्षितास्महे। लृट् धिक्षिष्यते धिक्षिष्येते धिक्षिष्यन्ते धिक्षिष्यसे धिक्षिष्येथे धिक्षिष्यध्वे धिक्षिष्ये धिक्षिष्यावहे धिक्षिष्यामहे। लोट् धिक्षतां धिक्षेतां धिक्षन्तां धिक्षस्व धिक्षेतां धिक्षध्वम् धिक्षै धिक्षावहै धिक्षामहे। लङ् अधिक्षता अधिक्षेताम् अधिक्षन्त अधिक्षताः अधिक्षेताम् अधिक्षध्वम् अधिक्षे अधिक्षावहि अधिक्षामहि। ततः विधिलिङ् धिक्षेता धिक्षेयातां धिक्षेरन् धिक्षेथाः धिक्षेयाथां धिक्षेध्वम् धिक्षेय धिक्षेवहि धिक्षेमहि। आशीर्लिङ् धिक्षिषीष्ट धिक्षिषीयास्तां धिक्षिषीरन् धिक्षिषिष्ठाः धिक्षिषीयास्तां धिक्षिषीध्वम् धिक्षिषीय धिक्षिषीवहि धिक्षिषीमहि। लुङ् अधिक्षिष्ट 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 अधिक्षिषाताम् अधिक्षिषत अधिक्षिष्ठाः अधिक्षिषाथाम् अधिक्षिध्वम् अधिक्षिषि अधिक्षिष्वहि अधिक्षिष्महि। ततः लृङ् अधिक्षिष्यत अधिक्षिष्येताम् अधिक्षिष्यन्त अधिक्षिष्यथाः अधिक्षिष्येताम् अधिक्षिष्यध्वम् अधिक्षिष्ये अधिक्षिष्यावहि अधिक्षिष्यामहि। अग्रे धातुः वर्तते वृक्षवर्णे। वर्णार्थे अयं धातुः वर्तते। तत्र वृक्षते ववृक्षे इति रूपद्वयं मूले प्रदत्तं वर्तते। अतः कथं रूपाणि? वृक्षते वृक्षेते वृक्षन्ते वृक्षसे वृक्षेथे वृक्षध्वे वृक्षे वृक्षावहे वृक्षामहे। ततः लिट् लिटि ववृक्षे एवं खलु। कथं ववृक्षे? वृक्ष ए वृवृक्ष ए उरुत् वरवृक्ष ए पुनः लादिशेषः ववृक्ष ए ववृक्ष ए ववृक्षे इति रूपम् एवं खलु। मूले लिटः एकं रूपं प्रदत्तं वर्तते, लटः अपि एकं दत्तमस्ति वृक्षते, लिटः अपि ववृक्षे इति। अतः ववृक्षे ववृक्षाते ववृक्षिरे ववृक्षिषे ववृक्षाथे ववृक्षिध्वे ववृक्षे ववृक्षिवहे ववृक्षिमहे। लुट् वृक्षिता वृक्षितारो वृक्षितारः वृक्षितासे वृक्षितासाथे वृक्षिताध्वे वृक्षिताहे वृक्षितास्वहे वृक्षितास्महे। लृट् वृक्षिष्यते वृक्षिष्येते वृक्षिष्यन्ते वृक्षिष्यसे वृक्षिष्येथे वृक्षिष्यध्वे वृक्षिष्ये वृक्षिष्यावहे वृक्षिष्यामहे। ततः अग्रे भवति लोट् वृक्षतां वृक्षेतां वृक्षन्तां वृक्षस्व वृक्षेतां वृक्षध्वम् वृक्षै वृक्षावहै वृक्षामहि। लङ् अवृक्षत अवृक्षेताम् अवृक्षन्त अवृक्षथाः अवृक्षेताम् अवृक्षध्वम् अवृक्षे अवृक्षावहि अवृक्षामहि। लिङ् वृक्षेत वृक्षेयातां वृक्षेरन् वृक्षेथाः वृक्षेयाथां वृक्षेध्वम् वृक्षेय वृक्षेवहि वृक्षेमहि। ततः लुङ् वृक्षिषीष्ट वृक्षिषीयास्तां वृक्षिषीरन् वृक्षिषीष्ठाः वृक्षिषीयास्थां वृक्षिषीध्वम् वृक्षिषीय वृक्षिषीवहि वृक्षिषीमहि। ततः
लङ् अवृक्षिष्ट अवृक्षिषाताम् अवृक्षिषत अवृक्षिष्ठाः अवृक्षिषाथाम् अवृक्षिध्वम् अवृक्षिषि अवृक्षिष्वहि अवृक्षिष्महि लृङ् अवृक्षिष्यत अवृक्षिष्येताम् अवृक्षिष्यन्त अवृक्षिष्यथाः अवृक्षिष्येथाम् अवृक्षिष्यध्वम् अवृक्षिष्ये अवृक्षिष्यामहि अवृक्षिष्यामहि। अग्रे वर्तते विद्योपादाने विद्यायाः ग्रहणार्थे अयं धातुः भवति। अपि च सकर्मकः अयम्, अतः लटि तत्र लटः एकं रूपं दत्तम् अस्ति शिक्षते इति। अतः शिक्षते शिक्षेते शिक्षन्ते शिक्षसे शिक्षेथे शिक्षध्वे शिक्षे शिक्षावहे शिक्षामहे। सम्यक्। ततः अग्रे भवति लिट् तत्र शिक्षेते नैव कथं रूपं भविष्यति शिशिक्षे एवं खलु शिक्षशिक्ष ए शिशिक्ष ए शिशिक्षे शिशिक्षे शिशिक्षाते शिशिक्षिरे शिशिक्षिषे शिशिक्षाथे शिशिक्षिध्वे शिशिक्षे शिशिक्षिवहे शिशिक्षिमहे। ततः लुट् शिक्षिता शिक्षितारो शिक्षितारः शिक्षितासे शिक्षितासाथे शिक्षिताध्वे शिक्षिताहे शिक्षितास्वहे शिक्षितास्महे। ततः लृट् शिक्षिष्यते शिक्षिष्येते शिक्षिष्यन्ते शिक्षिष्यसे शिक्षिष्येथे शिक्षिष्यध्वे शिक्षिष्ये शिक्षिष्यावहे शिक्षिष्यामहे। तदनन्तरं लङ् शिक्षतां शिक्षेतां शिक्षन्तां शिक्षस्व शिक्षेतां शिक्षध्वं शिक्षै शिक्षावहै शिक्षामहै। लङ् अशिक्षता अशिक्षेताम् अशिक्षन्त अशिक्षथाः अशिक्षेथाम् अशिक्षध्वम् अशिक्षे अशिक्षावहि अशिक्षामहि। ततः विधिलिङ्गलकारः शिक्षेत शिक्षेयातां शिक्षेरन् शिक्षेथाः शिक्षेयाथां शिक्षेध्वम् शिक्षेय शिक्षेवहि शिक्षेमहि। ततः आशीर्लिङ् शिक्षिशिष्ट शिक्षिषीयास्तां शिक्षिषीरन् शिक्षिशिष्ठाः शिक्षिषीयास्थां शिक्षिषीध्वम् शिक्षिषीय शिक्षिषीवहि शिक्षिषीमहि। लुङ् अशिक्षिष्टा अशिक्षिषाताम् अशिक्षिषत अशिक्षिष्ठाः अशिक्षिषाथाम् अशिक्षिध्वम् अशिक्षिषि अशिक्षिष्वहि अशिक्षिष्महि। तदनन्तरं लृङ् अशिक्षिष्यत अशिक्षिष्येताम् अशिक्षिष्यन्त अशिक्षिष्यथाः अशिक्षिष्येथाम् अशिक्षिष्यध्वम् अशिक्षिष्ये अशिक्षिष्यावहि अशिक्षिष्यामहि। एवं रूपाणि भवन्ति। समीचीनं। तदनन्तरं भिक्ष इति धातुः वर्तते। तत्र उच्यते मूले भिक्ष भिक्षायाम् अलाभे लाभे च इति। भिक्षार्थे अपि भवति लाभार्थे अपि भवति अलाभार्थे चापि भवति। भिक्षायां लाभे अलाभे च भिक्षायाः लाभः भवतु वा अथवा न भवतु उभयथापि भिक्षायाः अर्थे अयं धातुः प्रयुज्यते। तत्र लटि भिक्षते भिक्षेते भिक्षन्ते भिक्षसे भिक्षेथे भिक्षध्वे भिक्षे भिक्षावहे भिक्षामहे। तदनन्तरं लिट् बिभिक्षे बिभिक्षाते बिभिक्षिरे बिभिक्षिषे बिभिक्षाथे बिभिक्षिध्वे बिभिक्षे बिभिक्षिवहे बिभिक्षिमहे। सम्यक्। ततः लुट् भिक्षिता भिक्षितारो भिक्षितारः भिक्षितासे भिक्षितासाथे भिक्षिताध्वे भिक्षिताहे भिक्षितास्वहे भिक्षितास्महे। ततः लृट् भिक्षिष्यते भिक्षिष्येते भिक्षिष्यन्ते भिक्षिष्यसे भिक्षिष्येथे भिक्षिष्यध्वे भिक्षिष्ये भिक्षिष्यावहे भिक्षिष्यामहे। ततः लोट् भिक्षतां भिक्षेतां भिक्षन्तां
भिक्षस्व भिक्षेतां भिक्षध्वं भिक्षै भिक्षावहै भिक्षामहै। तदनन्तरं लङ् अभिक्षता अभिक्षेताम् अभिक्षन्त अभिक्षताः अभिक्षेताम् अभिक्षध्वम् अभिक्षे अभिक्षावहि अभिक्षामहि। ततः विधिलिङ्गकारः भिक्षेता भिक्षेयातां भिक्षेरन् भिक्षेताः भिक्षेयातां भिक्षेध्वं भिक्षेय भिक्षेवहि भिक्षेमहि। आशीलिङ्गकारः भिक्षिशीष्ट भिक्षिशीयास्तां भिक्षिशीरन् भिक्षिशीष्ठाः भिक्षिशीयास्तां भिक्षिशीध्वं भिक्षिशीय भिक्षिशीवहि भिक्षिशीमहि। ततः लङ् लुङ् अभिक्षिष्टा अभिक्षिषाताम् अभिक्षिषत अभिक्षिष्ठाः अभिक्षिषाताम् अभिक्षिध्वम् अभिक्षिषि अभिक्षिष्वहि अभिक्षिष्महि। लृङ् अभिक्षिष्यत अभिक्षिष्येताम् अभिक्षिष्यध्वम् अभिक्षिष्यथाः अभिक्षिष्येताम् अभिक्षिष्यत् नैव पुनः वदामि अभिक्षिष्यत अभिक्षिष्येताम् अभिक्षिष्यन्त मध्यमपुरुषः अभिक्षिष्यथाः अभिक्षिष्येताम् अभिक्षिष्यध्वम् अभिक्षिष्ये अभिक्षिष्यावहि अभिक्षिष्यामहि। एवम् उत्तमपुरुषे च रूपाणि अत्र भवन्ति। ततः अग्रे कथयति मूले क्लेश अव्यक्तायां वाची इति अस्ति। बाधने इति दुर्गः नाम बाधनार्थे अपि भवति इति दुर्गाचार्यः कथयति। एवं खलु अग्रे लटः एकं रूपं प्रदत्तं वर्तते। क्लेशते क्लेशेते क्लेशन्ते क्लेशसे क्लेशेते क्लेशध्वे क्लेशे क्लेशावहे क्लेशामहे इति बाधनार्थे अपि भवति इति दुर्गाचार्यः कथयति। अस्तु तदुक्तमेव। तदनन्तरं लिटः रूपं मूले एकं प्रदत्तं वर्तते चिक्लेशे। एवं खलु तत्र हलादिशेषः अभ्यासकार्यं भवति सर्वम्। अपि च ए इति भवति खलु तस्य इ इति भवति एजैघ्रस्वादेशे इति सूत्रबलात्। अतः चिक्लेशे चिक्लेशे चिक्लेशाते चिक्लेशिरे चिक्लेशिषे चिक्लेशाते चिक्लेशिध्वे चिक्लेशे चिक्लेशिवहे चिक्लेशिमहे एवं रूपाणि अत्र अवगन्तव्यानि। ततः लुटः रूपाणि क्लेशिता क्लेशितारु क्लेशितारः क्लेशितासे क्लेशितास्साथे क्लेशिताध्वे क्लेशिताहे क्लेशितास्वहे क्लेशितास्महे लृट् क्लेशिष्यते क्लेशिष्येते क्लेशिष्यन्ते क्लेशिष्यसे क्लेशिष्येथे क्लेशिष्यध्वे क्लेशिष्ये क्लेशिष्यावहे क्लेशिष्यामहे। ततः लोट् क्लेशतां क्लेशेतां क्लेशन्तां क्लेशस्व क्लेशेतां क्लेशध्वं क्लेशै क्लेशावहै क्लेशामहै। ततः लङ् अक्लेशत अक्लेशेताम् अक्लेशन्त अक्लेशथाः अक्लेशेताम् अक्लेशध्वम् अक्लेशे अक्लेशावहि अक्लेशामहि। ततः लिङ् क्लेशेत क्लेशेयातां क्लेशेरन् क्लेशेथाः क्लेशेयातां क्लेशेध्वं क्लेशेय क्लेशेवहि क्लेशेमहि। ततः लुङ् नैव आशीलिङ्ग आदौ अस्ति। क्लेशिशिष्ट क्लेशिशीयास्तां क्लेशिशीरन् क्लेशिशीष्ठाः क्लेशिशीयास्तां क्लेशिशीध्वं क्लेशिशीय क्लेशिशीवहि क्लेशिशीमहि। ततः लुङ् अक्लेशिष्ट अक्लेशिषाताम् अक्लेशिषत अक्लेशिष्ठाः अक्लेशिषाताम् अक्लेशिध्वम् अक्लेशिध्वम् अक्लेशिषि अक्लेशिष्वहि अक्लेशिष्महि। ततः लृङ् अक्लेशिष्यत अक्लेशिष्येताम् अक्लेशिष्यन्त अक्लेशिष्यथाः अक्लेशिष्येताम् अक्लेशिष्यध्वम् अक्लेशिष्ये अक्लेशिष्यावहि अक्लेशिष्यामहि। सम्यक्। तदनन्तरम् अग्रे तत्र धातुः भवति दक्षवृद्धौ शीघ्रार्थे एवं सः एव धातुः मूले दक्षवृद्धौ शीघ्रार्थे च इति
वृद्ध्यर्थकः अपि वर्तते, शीघ्रार्थकोऽपि वर्तते। सम्यक्। तर्हि लटि, लटः एकं रूपं दत्तं, दक्षते, लिटः अपि एकं रूपं दत्तं, ददक्षे, क्रमशः वदामः। तत्र लटि दक्षते, दक्षेथे, दक्षन्ते, दक्षसे, दक्षेथे, दक्षध्वे, दक्षे, दक्षावहे, दक्षामहे। लिटि ददक्षे, ददक्षिवहे, ददक्षिमहे, ददक्षिषे, नैव, ददक्षे, ददक्षाते, ददक्षिरे, ददक्षिषे, ददक्षाथे, ददक्षिध्वे, ददक्षे, ददक्षिवहे, ददक्षिमहे। सम्यक्। अधुना लुट् दक्षिता, दक्षितारौ, दक्षितारः, दक्षितासे, दक्षितासाथे, दक्षिताध्वे, दक्षिताहे, दक्षितास्वहे, दक्षितास्महे। तदनन्तरं लृट् दक्षिष्यते, दक्षिष्येते, दक्षिष्यन्ते, दक्षिष्यसे, दक्षिष्याथे, दक्षिष्यध्वे, दक्षिष्ये, दक्षिष्यावहे, दक्षिष्यामहे। ततः लङ् नैव लोट् दक्षतां, दक्षेतां, दक्षन्तां, दक्षस्व, दक्षेतां, दक्षध्वं, दक्षै, दक्षावहै, दक्षामहै। ततः लङ् अदक्षता, अदक्षेताम्, अदक्षन्तः, अदक्षथाः, अदक्षेताम्, अदक्षध्वम्, अदक्षे, अदक्षावहि, अदक्षामहि। ततः विधिलिङ्गकारः दक्षेत, दक्षेयातां, दक्षेरन्, दक्षेथाः, दक्षेयाथां, दक्षेध्वं, दक्षेय, दक्षेवहि, दक्षेमहि। ततः लुङ् दक्षिशीष्ट, दक्षिशीयास्तां, दक्षिशीरन्, दक्षिशीष्ठाः, दक्षिशीयास्थां, दक्षिशीध्वं, दक्षिशीय, दक्षिशीवहि, दक्षिशीमहि। ततः लुङ् अदक्षिष्ट, अदक्षिषाताम्, अदक्षिष्ट, अदक्षिषाताम्, अदक्षिषत, अदक्षिष्ठाः, अदक्षिषाथाम्, अदक्षिध्वम्, अदक्षिषि, अदक्षिष्वहि, अदक्षिष्महि। तदनन्तरं लृङ् अदक्षिष्यत, अदक्षिष्येताम्, अदक्षिष्यन्त, अदक्षिष्यथाः, अदक्षिष्येथाम्, अदक्षिष्यध्वम्, अदक्षिष्ये, अदक्षिष्यावहि, अदक्षिष्यामहि। समीचीनम्। ततः अग्रे वर्तते धातुः दीक्ष इति मूलधातुः। दीक्ष मौण्ड्ये ज्योपन, मौण्ड्य इज उपनयन नियमव्रतादेशेषु व्याख्याता कथयति दीक्षमौण्ड्येति पञ्चार्थाः नाम पञ्च अर्थाः अत्र वर्तन्ते इति भावः। एवं खलु मौण्ड्यं नाम मुण्डनं क्रियते खलु। तदनन्तरम् अग्रे उक्तम् इज्या यज्ञकरणविषयः। मौण्ड्य इज्या उपनयन यज्ञोपवीतसंस्कारः भवति खलु। एवं खलु। तदनन्तरं नियमविशेषधारणे व्रतादिषु व्रतग्रहणे च अयं धातुः नाम एतेषु अर्थेषु अयं धातुः प्रयुज्यते इति भावः। तर्हि कथं रूपाणि लटि दीक्षते, दीक्षेते, दीक्षन्ते, दीक्षसे, दीक्षेथे, दीक्षध्वे, दीक्षे, दीक्षावहे, दीक्षामहे। ततः अग्रे भवति लिट् लकारः। तस्य मूले एकं रूपं दत्तं दिदीक्षे। सम्यक्। अतः दिदीक्षे, दिदीक्षाते, दिदीक्षिरे, दिदीक्षिषे, दिदीक्षाथे, दिदीक्षिध्वे, दिदीक्षे, दिदीक्षिवहे, दिदीक्षिमहे एवं रूपाणि भवन्ति। ततः अग्रे भवति लुट् दीक्षिता, दीक्षितारौ, दीक्षितारः, दीक्षितासे, दीक्षितासाथे, दीक्षिताध्वे, दीक्षिताहे, दीक्षितास्वहे, दीक्षितास्महे। ततः लृट् दीक्षिष्यते, दीक्षिष्येते, दीक्षिष्यन्ते, दीक्षिष्यसे, दीक्षिष्येथे, दीक्षिष्यध्वे, दीक्षिष्ये, दीक्षिष्यावहे, दीक्षिष्यामहे। ततः लङ् नैव लोट् दीक्षतां, दीक्षेतां, दीक्षन्तां, दीक्षस्व, दीक्षेतां, दीक्षध्वं, दीक्षै, दीक्षावहै, दीक्षामहै। लङ् अदीक्षता, अदीक्षेताम्, अदीक्षन्त, अदीक्षेथाः, अदीक्षेथाम्, अदीक्षध्वम्, अदीक्षे, अदीक्षावहि, अदीक्षामहि।
तदनन्तरं लिङ् दीक्षेता दीक्षेयातां दीक्षेरन् दीक्षेथाः दीक्षेयाधां दीक्षेद्धं दीक्षेय दीक्षेवहि दीक्षेमहि। ततः आशिलिङ् दीक्षिषीष्ट दीक्षिषीयास्तां दीक्षिषीरन् दीक्षिषीष्ठाः दीक्षिषीयास्तां दीक्षिषीध्वं दीक्षिषीय दीक्षिषीवहि दीक्षिषीमहि। तदनन्तरं लुङ् अदीक्षिष्ट अदीक्षिषाताम् अदीक्षिषत अदीक्षिष्ठाः अदीक्षिषाथाम् अदीक्षिध्वम् अदीक्षिषि अदीक्षिष्वहि अदीक्षिष्महि। ततः लृङ् अदीक्षिष्यत अदीक्षिष्येताम् अदीक्षिष्यन्त अदीक्षिष्यथाः अदीक्षिष्येथाम् अदीक्षिष्यध्वम् अदीक्षिष्ये अदीक्षिष्यावहि अदीक्षिष्यामहि। सम्यक्। तदनन्तरं व्याख्याता तु षेण्डृधातोः विषये कथयति, परन्तु मूले तत्र ईक्ष इति धातुः वर्तते। ईक्षदर्शने ईक्षाञ्चक्रे इति कथयति। लिटः रूपं प्रददाति कथयति। अन्यानि रूपाणि वयं कथयामः। तत्र लटि ईक्षते ईक्षेते ईक्षन्ते ईक्षसे ईक्षेथे ईक्षध्वे ईक्षे ईक्षावहे ईक्षामहे। अयम् इजादिः वर्तते, गुरुमान् अपि वर्तते। अतः आमः आम् प्रत्ययः भवति, कृभ्वादीनां च अनुप्रयोगः भवति। अतः कृधातोः अनुप्रयोगपक्षे ईक्षाञ्चक्रे ईक्षाञ्चक्राते ईक्षाञ्चक्रिरे ईक्षाञ्चक्राथे नैव ईक्षाञ्चक्रिषे मध्यमपुरुषस्य एकवचने ईक्षाञ्चक्राथे ईक्षाञ्चक्रिढ्वे ईक्षाञ्चक्रे ईक्षाञ्चक्रिवहे ईक्षाञ्चक्रिवहे। भुवः अनुप्रयोगे ईक्षां बभूव ईक्षां बभूवतुः ईक्षां बभूवुः ईक्षां बभूविथ ईक्षां बभूवथुः ईक्षां बभूव ईक्षां बभूव ईक्षां बभूविव ईक्षां बभूविम। तदनन्तरम् अस्धातोः अनुप्रयोगे ईक्षामास ईक्षामासतुः ईक्षामासुः ईक्षामासिथ ईक्षामासतुः ईक्षामास ईक्षामास ईक्षामासिव ईक्षामासिम। तदनन्तरम् अग्रे वर्तते तत्र लोट् नैव लुट् ईक्षिता ईक्षितारौ ईक्षितारः ईक्षितासे ईक्षितासाथे ईक्षितात्थे ईक्षिताहे ईक्षितास्महे ईक्षितास्महे। तदनन्तरं लृट् ईक्षिष्यते ईक्षिष्येते ईक्षिष्यन्ते ईक्षिष्यसे ईक्षिष्येथे ईक्षिष्यध्वे ईक्षिष्ये ईक्षिष्यावहे ईक्षिष्यामहे। लृट् जातः खलु। तदनन्तरं लोट् ईक्षताम् ईक्षेताम् ईक्षन्ताम् ईक्षस्व ईक्षेथाम् ईक्षध्वम् ईक्षै ईक्षावहै ईक्षामहि। तदनन्तरं लङ् आर्जादीनाम् आटश्च इति स्मर्तव्यम्। अतः ऐक्षत ऐक्षेताम् ऐक्षन्त ऐक्षथाः ऐक्षेथाम् ऐक्षध्वम् ऐक्षे ऐक्षावहि ऐक्षामहि। समीचीनम्। तदनन्तरं विधिलिङ्लकारः ईक्षेत ईक्षेयाताम् ईक्षेरन् ईक्षेथाः ईक्षेयाथाम् ईक्षेध्वम् ईक्षेय ईक्षेवहि ईक्षेमहि। सम्यक्। ततः आशीलिङ्लकारः नैव लुङ्लकारः नैव आशीलिङ्लकारः एव। ईक्षिषीष्ट ईक्षिषीयास्ताम् ईक्षिषीरन् ईक्षिषीष्ठाः ईक्षिषीयास्ताम् ईक्षिषीध्वम् ईक्षिषीय ईक्षिषीवहि ईक्षिषीमहि। ततः अग्रे लुङ्लकारः ऐक्षिष्ट ऐक्षिषाताम् ऐक्षिषत ऐक्षिष्ठाः ऐक्षिषाथाम् ऐक्षिध्वम् ऐक्षिषि ऐक्षिष्वहि ऐक्षिष्महि। ततः लृङ्लकारः ऐक्षिष्यत ऐक्षिष्येताम् ऐक्षिष्यन्त ऐक्षिष्यथाः ऐक्षिष्येथाम् ऐक्षिष्यध्वम् ऐक्षिष्ये ऐक्षिष्यावहि ऐक्षिष्यामहि। समीचीनम्। तदनन्तरम् अग्रे भवति ईश गतिहिंसादर्शनेषु एवं खलु।
गत्यर्थकः अयं हिंसार्थकः दर्शनार्थकश्च। अयमपि इजादिः गुरुमांश्च भवति, अतः लिटः एकं रूपम् ईशानचक्रे मूले प्रदत्तं वर्तते। अन्यानि रूपाणि वयं वदामः। आं लटि तत्र ईशते ईशेते ईशन्ते ईशसे ईशेथे ईशध्वे ईशे ईशावहि ईशावहे ईशामहे। ततः लिटि ईशानचक्रे ईशानचक्राते ईशानचक्रिरे ईशानचक्रुषे ईशानचक्राथे ईशानचक्रिढ्वे ईशानचक्रे ईशानचक्रुवहे ईशानचक्रिमहे। भुवः अनुप्रयोगे ईशां बभूव ईशां बभूवतुः ईशां बभूवुः ईशां बभूविथ ईशां बभूवथुः ईशां बभूव ईशां बभूव ईशां बभूविव ईशां बभूविम। तदनन्तरम् अग्रे भवति अस अनुप्रयोगः, असः अनुप्रयोगः ईशामास ईशामासतुः ईशामासुः ईशामासितः ईशामासथुः ईशामास ईशामास ईशामासिव ईशामासिम। अग्रे लुट् ईशिता ईशितारौ ईशितारः ईशितासि ईशितासे ईशितासाथे ईशिताध्वे ईशिताहे ईशितास्वहे ईशितास्महे। ततः लृट् ईशिष्यते ईशिष्येते ईशिष्यन्ते ईशिष्यसे ईशिष्येथे ईशिष्यध्वे ईशिष्ये ईशिष्यावहे ईशिष्यामहे। ततः लोट् ईशताम् ईशेताम् ईशन्ताम् ईशस्व ईशेथाम् ईशध्वम् ईशै ईशावहै ईशामहै। लङ् आडजादिनाम् आटश्च ऐषत ऐषेताम् ऐषन्त ऐषथाः ऐषेथाम् ऐषध्वम् ऐषे ऐषावहि ऐषामहि। लिङ् ईशेत ईशेयाताम् ईशेरन् ईशेथाः ईशेथाम् ईशेयाथाम् ईशेध्वम् ईशेय ईशेवहि ईशेमहि। आशीलिङ्गलकारः ईशिशिष्ट ईशिशीयास्ताम् ईशिशीरन् ईशिशिष्ठाः ईशिशीयास्ताम् ईशिशीध्वम् ईशिशीय ईशिशीवहि ईशिशीमहि। ततः लुङ् लुङ् इति न लङ् नैव लुङ् लुङ् ऐशिष्ट ऐशिषाताम् ऐशिषत ऐशिष्ठाः ऐशिषाथाम् ऐशिध्वम् ऐशिषि ऐशिष्वहि ऐशिष्महि। एवं खलु। तदनन्तरं लृङ्लकारः ऐशिष्यत ऐशिष्येताम् ऐशिष्यन्त ऐशिष्यथाः ऐशिष्येथाम् ऐशिष्यध्वम् ऐशिष्ये ऐशिष्यावहि ऐशिष्यामहि। समीचीनं। ततः अग्रे वर्तते धातुः भाषव्यक्तायां वाचि मूले लटः एकं रूपं दत्तं भाषते इति। अस्माभिः प्रसिद्धतया अस्य धातोः प्रयोगः सम्भाषणसमये क्रियते। अतः अस्य भाषते भाषेते भाषन्ते भाषसे भाषेथे भाषध्वे भाषे भाषावहे भाषामहे इत्यादीनि रूपाणि लटि लिटि बभाषे बभाषाते बभाषिरे बभाषिषे बभाषाथे बभाषिध्वे बभाषे बभाषिवहे बभाषिमहे। ततः लुट् भाषिता भाषितारौ भाषितारः भाषितासे भाषितासाथे भाषिताध्वे भाषिताहे भाषितास्वहे भाषितास्महे। लृटि भाषिष्यते भाषिष्येते भाषिष्यन्ते भाषिष्यसे भाषिष्येथे भाषिष्यध्वे भाषिष्ये भाषिष्यावहे भाषिष्यामहे। लोटि भाषतां भाषेतां भाषन्तां भाषस्व भाषेतां भाषध्वम् भाषै भाषावहै भाषामहै। ततः लङ् अभाषत अभाषेताम् अभाषन्त अभाषथाः अभाषेताम् अभाषध्वम् अभाषे अभाषावहि अभाषामहि। ततः विधिलिङ् भाषेत भाषेयातां भाषेरन् भाषेथाः भाषेयाथां भाषेध्वम् भाषेय भाषेवहि भाषेमहि। समीचीनं। तदनन्तरम् आशीलिङ्गलकारः भवति भाषिशिष्ट भाषिषीयास्तां भाषिषीरन् भाषिशिष्ठाः भाषिषीयास्थां भाषिषीध्वम् भाषिषीय भाषिषीवहि भाषिषीमहि। ततः लुङ् अभाषिष्ट अभाषिषाताम् अभाषिषत अभाषिष्ठाः अभाषिषाथाम् अभाषिध्वम् अभाषिषि अभाषिष्वहि अभाषिष्महि। ततः लृङ्
अभाषिष्यता अभाषिष्येताम् अभाषिष्यन्त अभाषिष्यथाः अभाषिष्येथाम् अभाषिष्यध्वम् अभाषिष्ये अभाषिष्यावहि अभाषिष्यामहि। समीचीनं। तदनन्तरम् अग्रे भवति धातुः वर्ष। स्नेहने दन्त्योष्ठादिः मूले एकं रूपं प्रदत्तं ववर्षे। एवं किल। अतः अस्य रूपाणि अधुना वदामः। तत्र लटि तावत् वर्षते वर्षेते वर्षन्ते वर्षसे वर्षेथे वर्षध्वे वर्षे वर्षावहे वर्षामहे एवं रूपाणि। ततः लिटि ववर्षे ववर्षिरे ववर्षे ववर्षाते ववर्षिरे ववर्षिषे ववर्षाथे ववर्षिध्वे ववर्षे ववर्षिवहे ववर्षिमहे। लुट् वर्षिता वर्षितारौ वर्षितारः वर्षितासे वर्षितासाथे वर्षिताध्वे वर्षिताहे वर्षितास्वहे वर्षितास्महे। ततः लृट् वर्षिष्यते वर्षिष्येते वर्षिष्यन्ते वर्षिष्यसे वर्षिष्येथे वर्षिष्यध्वे वर्षिष्ये वर्षिष्यावहे वर्षिष्यामहे। ततः लोट् वर्षतां वर्षेतां वर्षन्तां वर्षस्व वर्षेथां वर्षध्वं वर्षै वर्षावहै वर्षामहै। ततः लङ् अवर्षता अवर्षेताम् अवर्षन्त अवर्षथाः अवर्षेथाम् अवर्षध्वम् अवर्षे अवर्षावहि अवर्षामहि। ततः विधिलिङ्लकारः वर्षेत वर्षेयातां वर्षेरन् वर्षेथाः वर्षेयाथां वर्षेध्वं वर्षेय वर्षेवहि वर्षेमहि। आशीलिङ्लकारः वर्षिषीष्ट वर्षिषीयास्तां वर्षिषीरन् वर्षिषीष्ठाः वर्षिषीयास्थां वर्षिषीध्वं वर्षिषीय वर्षिषीवहि वर्षिषीमहि। आशीर्लिङ्ग् नैव लुङ्लकारः अवर्षिष्ट अवर्षिषाताम् अवर्षिषत अवर्षिष्ठाः अवर्षिषाथाम् अवर्षिध्वम् अवर्षिषि अवर्षिष्वहि अवर्षिष्महि। तदनन्तरं लृङ्लकारः अवर्षिष्यत अवर्षिष्येताम् अवर्षिष्यन्त अवर्षिष्यथाः अवर्षिष्येथाम् अवर्षिष्यध्वम् अवर्षिष्ये अवर्षिष्यावहि अवर्षिष्यामहि। समीचीनं। ततः अग्रे वर्तते गेषृ इति धातुः। गेषृ अन्विच्छायाम् इत्यस्ति। अन्विच्छा अन्वेषणम् उक्तं खलु। तत्र कथयति ग्लेष्टृ इत्येके एवं खलु। ग्लेष्टृ इत्यपि केचन एतं कथयन्ति। अन्विच्छा अन्वेषणम् अन्विच्छा अन्वेषणम् इति भवति इति भावः। समीचीनम्। अतः अत्र लटि तावत् गेषते गेषेते गेषन्ते गेषसे गेषेथे गेषध्वे गेषे गेषावहे गेषामहे। लिटि जिगेषे जिगेषाते जिगेषिरे जिगेषिषे जिगेषाथे जिगेषिध्वे जिगेषिषे जिगेषे जिगेषिवहे जिगेषिमहे। लुटि गेषिता गेषितारो गेषितारः गेषितासे गेषितासाथे गेषिताध्वे गेषिताहे गेषितास्वहे गेषितास्महे। लृटि गेषिष्यते गेषिष्येते गेषिष्यन्ते गेषिष्यसे गेषिष्येथे गेषिष्यध्वे गेषिष्ये गेषिष्यावहे गेषिष्यामहे। लोटि गेषतां गेषितां गेषन्तां गेषस्व गेषेथां गेषध्वं गेषै गेषावहे गेषामहे। लङि अगेषत अगेषताम् अगेषन्त अगेषतः अगेषेथाम् अगेषध्वम् अगेषे अगेषावहि अगेषामहि। लिङि गेषेत गेषयातां गेषेरन् गेषेथाः गेषयाथां गेषेध्वं गेषय गेषेवहि गेषेमहि। ततः आशीर्लिङि गेषिशिष्ट गेषिषीयास्तां गेषिषीरन् गेषिशिष्ठाः गेषिषीयास्तां गेषिषीध्वं गेषिषीय गेषिषीवहि गेषिषीमहि। लुङि अगेशिष्ट अगेशिषाताम् अगेशिध्वम् अगेशिष्ट अगेशिषाताम् अगेशित अगेशिषत अगेशिष्ठाः अगेशिषाथाम् अगेशिध्वम् अगेशिषि अगेशिष्वहि अगेशिष्महि। लृङि अगेशिष्यत अगेशिष्येताम् अगेशिष्यन्त अगेशिष्यथाः अगेशिष्येथाम् अगेशिष्यध्वम् अगेशिष्ये अगेशिष्यावहि अगेशिष्यामहि। अत्र मतभेदेन अपि वर्तते धातुः। अस्य रूपाणि वयं श्वः वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिरहर्तिमं तौष्टुयमानोऽप्यगुणो विभृविजयते तरां। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भ्वादिप्रकरणस्यास्य अस्माकं क्रमे अष्टाधिकशततमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।